इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः रूपलाल शर्मा। मुख्यवार्ताः। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना छत्रपति शिवाजी महाराजस्य महत्तमा प्रतिमा सिन्धुदुर्ग जनपदस्य राजकोट दुर्गे समुद्घाटिता। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना प्रोक्तं यत् संसद भवनम् अति महत्वपूर्णं स्थानमस्ति यत्र भारतस्य विकासस्य आधारशिला स्थाप्यते, अथ च अत्र जनाकाङ्क्षाः अपि पूर्यन्ते। जोराम पीपुल्स मूवमेंट इति दलेन मिजोरम विधानसभायां पूर्णबहुमतं समधिगतम्। अपि च ऋतुविभागेन सागरीय चक्रवातीय झञ्झावातम् अधिकृत्य आन्ध्रप्रदेशस्य तटवर्ती क्षेत्रेषु रक्तसञ्चेतना सञ्चारिता अस्ति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य महाराष्ट्रस्य सिन्धुदुर्ग जनपदस्य राजकोट दुर्गे छत्रपति शिवाजी महाराजस्य प्रतिमायाः अनावरणम् अकरोत्। श्री मोदी अत्र अवसरे 23-200तमवर्षीय नौसेना दिवस समारोहे अपि भागं गृहीतवान्। प्रधानमन्त्री सिन्धुदुर्गस्य तारकर्ली सागरीयतटात् भारतीय नौसैन्यबलस्य जलपोतस्य विमानानां परिचालन प्रदर्शनीमपि अवलोकितवान्। ध्यातव्यम् अस्ति यत् प्रत्येकस्मिन् वर्षे दिसम्बर मासस्य 4 दिनाङ्कः नौसैन्यदिवसत्वेन आमान्यते। अस्मिन् अवसरे प्रधानमन्त्रिणा नौसैनिकानां प्रशंसा कृता, अपि च तेभ्यः वर्धापनानि अपि प्रदत्तानि। संसदः शीतकालिकं सत्रम् अद्यारभ्य प्रारब्धम्। प्रथमे दिवसे केन्द्रीय विश्वविद्यालय संशोधन विधेयकं 23+200 इति लोकसभायां प्रस्तुतम्। विधेयकस्य उद्देश्यं तेलंगानायां समक्का सरक्का केन्द्रीय जनजातीय विश्वविद्यालयस्य स्थापनार्थम् अधिनियमः 2009 इति संशोधनीयो वर्तते। केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधानः सदने विधेयकं प्रास्तौत्। ततः परं गतसत्रकाले बसपेति दलस्य दानिश अंसारी संबद्ध प्रकरणं बसपेति दलीय सांसदैः उत्थापितं। तेषां कथनम् आसीत् यत् गतसत्रे भाजपेति दलीयेन लोकसभा सांसदेन रमेश विधुड़ीवर्येण दानिशं विरुध्य आपत्तिजनकटिप्पणी विहिता आसीत्। सदस्यानां कोलाहलकारणात् लोकसभा मध्याह्न 2 वादनं यावत् स्थगिता। अनेन सहैव निम्नसदनेन तेषां 6 पूर्वसदस्यानां कृते अपि श्रद्धाञ्जलिः समर्पितः, येषां निधनं जातमासीत्। राज्यसभया अपि स्वीय पूर्व 5 सदस्यानां कृते श्रद्धाञ्जलिः समर्पितः। संसदः शीतकालिकसत्रम् अस्य मासस्य 22 दिनाङ्कपर्यन्तं सम्प्रवर्तयिष्यते। अपि च अस्मिन् सत्रे 19 विधेयकेषु चर्चा भविष्यति। सत्रस्य आरम्भात् पूर्वं प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना संसदः बहिः सञ्चारतन्त्रैः सह वार्तालापः कृतः। तत्र श्रीमोदिना कथितं यत् लोकतन्त्रस्य मन्दिरं संसद् वर्तते, सा च जनाकाङ्क्षाणां सम्पूर्तये विकसितभारतस्य च आधारशिलां स्थापयितुं किञ्चन महत्त्वपूर्णमञ्चत्वेन वर्तते। प्रधानमन्त्रिणा सांसदाः साग्रहं निवेदिताः यत् यानि विधेयकानि तत्र संसत्पटले स्थापयिष्यन्ते तेषां विषये ते सांसदसदस्याः गहनचर्चां कुर्युः। तदर्थं च सज्जीभूय आगमिष्यन्ति तर्हि वरं भविष्यति। तेन इदमपि प्रोक्तं यत् यदा एतस्य नवीन संसद भवनस्य उद्घाटनं जातम् आसीत् तदा अत्र किञ्चन लघुसत्रं जातम् आसीत्। अपि च कश्चन ऐतिहासिक निर्णयः अपि स्वीकृतः आसीत्। प्रधानमन्त्रिणा प्रोक्तं यत् अन्तिमपादक्रमे विद्यमानानां महिलानां, यूनां, कृषकाणां, निर्धनानां च सशक्तीकरणेन देशस्य समुज्ज्वल भविष्यस्य मार्गम् आविष्क्रियते। श्रीमोदिना इदमपि कथितं यत् विपक्षी सांसदसदस्याः विपक्षीदलानि च संसत्कार्ये सहयोगं कुर्युः, अपि च सकारात्मकदृष्ट्या चिन्तयेयुः। प्राप्तपराजयस्य प्रतीकारदृष्ट्या संसदि कोलाहलं कलहं वा न कुर्युः। संसदि विद्वेषः नकारात्मकता च न शोभते, तच्च लोकतन्त्राय अपि समीचीना नास्ति। प्रधानमन्त्रिणा इदमपि कथितं यत् लोकतन्त्रस्य कृते विपक्षः अपि महत्त्वपूर्णस्थानं विधत्ते, परन्तु तेन तावता एव सक्षमेण भवितव्यं स्यात्। मिजोरम प्रदेशे जोरम पीपुल्स मूवमेंट ZPM इत्यनेन दलेन 40 सदस्ययुतायां विधानसभायां 27 आसनानि विजित्य पूर्णबहुमतं समधिगतम्। सत्तासीनेन मिजो नेशनल फ्रंट इति दलेन 9 आसनानि विजितानि। एकस्मिन् आसने च गणनायाम् अग्रे अस्ति। भाजपेति दलेन आसनद्वयं विजितं, कांग्रेस दलेन च
एकम् आसनं तत्र विजितं। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। आन्ध्रप्रदेशस्य सर्वेषु तटीयजनपदेषु अतिवृष्टिः भविष्यति इति रक्तसङ्केतचिह्नम् उद्घोषितं वर्तते। यतोहि चक्रवात माइकांग इति राज्यस्य दक्षिणी तटस्य तमिळ्नाडुराज्यस्य च पार्श्वस्थैः जनपदैः सह बङ्गालस्य खाते गभीरचक्रवातीय झञ्झावाते परिवर्तितः। तस्मात् कारणात् राज्ये विद्यालयाः पिहिताः, वायुयान गमनागमनं रेलयानसञ्चालनं चापि स्थगितम्। आन्ध्रप्रदेशस्य सर्वेषु तटीयजनपदेषु अद्य श्वः च महती वृष्टिः भविष्यति इति अपि तत्र पूर्वसूचना वर्तते। इण्डोनेशिया देशस्य मरापी नामके स्थाने सञ्जाते ज्वालामुखी विस्फोटेन 11 पदयात्रिणाः मृताः, शेषाश्च तत्र कथञ्चित् रक्षिताः। ज्वालामुखिना 3000 मीटरात्मक ऊर्ध्वं यावत् भस्म प्रक्षेपितं। जकार्तायाः आपदोद्धारसङ्घानुसारम् 19,800 मीटरात्मकः उन्नतः ज्वालामुखी मध्याह्न 3 प्रायः विस्फोटितः। अधिकारिभिः उक्तं यत् ज्वालामुखिनः भस्म धूलयश्च तीव्रतया निकटवर्तीषु जनपदेषु प्रसारिताः। प्रसार्यमाणेषु चित्रेषु वाहनानि, मार्गाः च भस्मच्छादितानि सन्दृश्यन्ते। केन्यादेशस्य राष्ट्रपतिः विलियम सामोई रूटो अद्य मध्याह्ने 3 दिवसीय यात्रायां नवदेहलीं सम्प्राप्तः। तेन सह एकम् अधिकारिणाम् उच्चस्तरीय प्रतिनिधिमण्डलमपि समागतमस्ति। राष्ट्रपतेः रूटो इत्यस्य कार्यकालेऽस्मिन् प्रथमा भारतयात्रा वर्तते। तस्य श्वः राष्ट्रपतिभवने स्वागतं विधास्यते। श्वः राष्ट्रपति रूटो प्रधानमन्त्रिणा श्री नरेन्द्रमोदिना सह विस्तृतचर्चां विधास्यति। सन्ध्यायां च सः राष्ट्रपतिना द्रौपदी मुर्मुवर्यया सह अपि सम्मेलनं करिष्यति। राष्ट्रपतिः मुर्मु अतिथिभ्यः राजकीयभोजस्य अपि आयोजनं तत्र करिष्यति। देशस्य पृथक पृथक भागेषु विकसित भारत संकल्प यात्रा सम्प्रवर्तते। यात्रान्तर्गतं केन्द्रीय प्रमुख कल्याण कार्यक्रमाणां विषये सूचना प्रसारणस्य उद्देश्येन सूचना शिक्षा संचारवाहनं देशस्य प्रत्येकं कोणं यावत् प्राप्नोति। लद्दाखे अपि सुदूरक्षेत्रेषु जनैः विकासवाहनस्य स्वागतं कृतं। जनैः सर्वकारस्य कृते अपि धन्यवादाः समर्पिताः यत् अन्तिमजनं यावत् सम्प्रति विकासकार्याणां लाभः गच्छति। तेन जनाः अतीव सन्तुष्टाः तत्र सन्दृश्यन्ते। एकस्मिन् संचारमाध्यमे प्रदत्ते सन्देशे रक्षामन्त्रिणा राजनाथसिंहेन नौसैनिकाः तेषां परिजनाश्च अभिनन्दिताः। श्रीसिंहेन उक्तं यत् नौसेना परिश्रम पराक्रमयोः प्रतीकभूता अस्ति। तेन देशस्य सागरीय तटरक्षायै अपि नौसैनिकाः तेषां च उत्कृष्टसेवायै समर्पणाय चापि अभिनन्दिताः। अस्मिन्नेव प्रसंगे सूचना प्रसारण मंत्रिणा अनुराग सिंह ठाकुरेणापि वर्धापनसन्देशः प्रसारितः। प्रधानमन्त्रिणा अपि नौसेना दिवसस्य शुभकामनाः सैनिकेभ्यः प्रदत्ताः। अपि च उक्तं यत् एते सैनिकाः बहु समीचीनं कार्यं कुर्वन्ति। तेषां कारणाच्च अस्माकं तत्र समुद्रीयसीमाः सुरक्षिताः सन्ति। मुख्यवार्ताः पुनरेकवारं। प्रधानमन्त्रिणा श्री नरेन्द्रमोदिना छत्रपति शिवाजी महाराजस्य महत्तमा प्रतिमा सिन्धुदुर्गजनपदस्य राजकोटदुर्गे समुद्घाटिता। प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रोक्तं यत् संसद्भवनम् अति महत्त्वपूर्णं स्थानमस्ति यत्र भारतस्य विकासस्य आधारशिला स्थाप्यते। अथ च अत्र जनाकाङ्क्षाः अपि पूर्यन्ते। जोराम पीपुल्स मूवमेंट इति दलेन मिजोरम विधानसभायां पूर्णबहुमतं सम्प्राप्तम्। अपि च ऋतुविभागेन सागरीय चक्रवातीय झञ्झावातम् अधिकृत्य आन्ध्रप्रदेशे सूचना समुद्घाटिता इति वार्ताः।